श्रीमहालक्ष्मीहृदयस्तवः। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां श्रीवैकुण्ठे लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भे लक्ष्मी परिपूर्णं हिरण्मयि समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघ्रे कृपामयि त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयि स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्काला मयि तिष्ठतु यथा वैकुण्ठनगरे तथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादिमहालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां श्रीवैकुण्ठे स्थिते लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भे स्थिते लक्ष्मी परिपूर्णं हिरण्मयि समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघ्रे कृपामयि त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्काला मयि तिष्ठतु। यथा वैकुण्ठनगरे तथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादिमहालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठे लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भे लक्ष्मी परिपूर्णं हिरण्मयि समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघ्रे कृपामयि त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्काला मयि तिष्ठतु। यथा वैकुण्ठनगरे तथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादिमहालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते। प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे। इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं। सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठे लक्ष्मी समागच्छ ममाग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णं हिरण्मयि। समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं। शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघे कृपामयि। त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे। त्वत्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी। स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्कालामयि तिष्ठतु। यथा वैकुण्ठनगरे तथैव क्षीरसागरे। तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते। प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते। प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे। इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं। सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठे स्थिते लक्ष्मी समागच्छ ममाग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णं हिरण्मयि। समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघ्रे कृपामयि। त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे। त्वत्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयि। स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्काला मयि तिष्ठतु। यथा वैकुण्ठनगरे तथैव क्षीरसागरे। तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते। प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते। प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः। सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः। महालक्ष्मी समुद्दिश्य निशि भार्गववासरे। इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं। सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठे लक्ष्मी समागच्छ ममाग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णं हिरण्मयि। समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघ्रे कृपामयि। त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे। त्वत्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयि। स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्काला मयि तिष्ठतु। यथा वैकुण्ठनगरे तथैव क्षीरसागरे। तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादिमहालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठे लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णं हिरण्मयि समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघे कृपामयि त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्गर्भगतहेमादीन् समपर्दर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्कालामयि तिष्ठतु। यथा वैकुण्ठनगरे तथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादिमहालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठे स्थिते लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णं हिरण्मयि। समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघ्रे कृपामयि। त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे। त्वत्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयि। स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्काला मयि तिष्ठतु। यथा वैकुण्ठनगरे तथैव क्षीरसागरे। तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादिमहालक्ष्मी विष्णुवामाङ्कसंस्थिते। प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते। प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः। सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे। इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं। सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठे स्थिते लक्ष्मी समागच्छ ममाग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णं हिरण्मयि। समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघ्रे कृपामयि। त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे। त्वद्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविष्ट लक्ष्मी त्वं स्थिरा भव हिरण्मयी, स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्काला मयि तिष्ठतु। यथा वैकुण्ठनगरे तथैव क्षीरसागरे, तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते, प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते, प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः, सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे, इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं, सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठे लक्ष्मी समागच्छ ममाग्रतः, नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं, वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते, विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे, त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णं हिरण्मयि, समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले, प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं, शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघ्रे कृपामयि, त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे, त्वद्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविष्ट लक्ष्मी त्वं स्थिरा भव हिरण्मयी, स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्काला मयि तिष्ठतु। यथा वैकुण्ठनगरे तथैव क्षीरसागरे, तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते, प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते, प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः, सुवर्णदृष्टिं कुरु मे गृहे श्रीः। फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे, इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां श्रीवैकुण्ठे लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे त्वत्कृपया दृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णं हिरण्मयि समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोघ्रे कृपामयि त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्गर्भगतहेमादीन् समप्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी स्थिरा भव सुप्रीत्या प्रसन्ना वरदा भव। सादरे मस्तकं हस्तं मम तव कृपयार्पय। सर्वराजगृहे लक्ष्मी त्वत्कालामयि तिष्ठतु यथा वैकुण्ठनगरे तथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। आध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धनधान्यसमन्विते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरु तां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः फलश्रुतिः महालक्ष्मी समुद्दिश्य निशि भार्गववासरे। इदं श्रीहृदयं जपत्वा शतवारं धनी भवेत्। श्रीलक्ष्मीहृदयस्तवः सम्पूर्णम्।